అనంతపురం జిల్లా తాడిపత్రి పట్టణంలోని పెన్నా నది ఒడ్డున ఉన్నటువంటి అతి పురాతనమైన ఆలయాలలో ఒకటైన శ్రీ బుగ్గ రామలింగేశ్వర స్వామి ఆలయాన్ని తాడిపత్రి మున్సిపల్ చైర్మన్ జేసీ ప్రభాకర్ రెడ్డి దర్శించుకున్నారు. వేద మంత్రాలతో ఆలయ పూజారులు మున్సిపల్ చైర్మన్ జేసీ ప్రభాకర్ రెడ్డిని ఆశీర్వదించారు. विजयमनाम्यः यजमानस्य पवनकुमारेड्नामधेयस्य द्रौपद्याः संयुक्तानाम्यः आर्यन्नामधेयस्यापेक्षानाम्यः यजमानस्य विरुमुद्गोत्रोद्भवस्य यजमानस्य नामधेयस्य प्रभाकरेड्नामधेयस्य द्रौपद्याः उमादेवीनाम्यः कुमारस्य अश्मितरेड्नामधेयस्य धर्मपत्न्याः निखिलारेड्नामदेवत्याः विभयोर्गर्भनियोजातकस्य पुत्रस्य पुत्रिकायाः ऐहिकानां शिवशम्भोराग्नेया प्रवर्तमानस्यास्य ब्रह्मणः द्वितीयपरार्धे एतवराहकल्पे वैवस्वतमन्वन्तरे ग्रयुगे प्रणोपादे जुह्वोद्वेपे व्रतवलहे भारतखण्डे मेलोपलक्ष्मीभागे वीरस्य नीलदिक्प्रदेशे करुणानदीतीरे रामैक्ये स्वस्मामीरम् इन्द्रस्तोगेन पादेन तेन सवरेण रक्षा श्रीबन्धराय जसवस्तोमो जनात्रोद्दममहर्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वदेवतेनाप्नोति सर्वं जयति। ओम शतमानं भवति शतायुः पुरुषस्यतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति धनं धान्यं पशुं बहुकीर्तिलाभं शतसंवत्सरं शतं दीर्घमायुः यजमानस्य आयुरारोग्यैश्वर्याभिवृद्धिरस्तु वाञ्छाफलसिद्धिरस्तु धनकनकवस्तुवाहन व्यवहार व्यापाराभिवृद्धिरस्तु यजमानस्य पुत्रपौत्र गोत्रवंशाभिवृद्धिरस्तु यजमानस्य ताडिपत्यपट्टनपुराभिवृद्धिरस्तु यजमानस्य कुटुम्बानां सदा श्री पार्वती समेत श्री बुग्गरामलिंगेश्वर स्वामी देवता दिव्य संपूर्ण अनुग्रह करुणा कृपा कटाक्ष सिद्धिरस्तु तदास्तु।